ॐ भद्रं कर्णेभिः देवाः भद्रं पश्येमाक्षीयजत्राः स्थिरैरङ्गैः स्तुष्ट्वा पुंसस्तनूभिः व्यशेमदेवहितं यदायुः स्वस्ति न इन्द्रो वृद्धश्रवाः स्वस्ति नः पोषा विश्ववेदाः स्वस्ति नस्तार्क्ष्यो अरिष्टनेमिः स्वस्ति नो बृहस्पतिर्दधातु ॐ शान्तिः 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 ॐ नमस्ते गणपतये त्वमेव प्रत्यक्षं प्रत्यक्षन्तत्वमसि त्वमेव केवलं कर्तासि त्वमेव केवलं धर्तासि त्वमेव केवलं हर्तासि त्वमेव सर्वं खलविदम् ब्रह्मासि त्वं साक्षादात्मासि नित्यं ऋतं वच्मि सत्यं वच्मि अवत्वम् माम् अववक्तारम् अवश्रोतारम् अवधातारम् अवधातारम् अवानुचानमवशिष्यम् अवपश्चात्ता आत् अवपुरस्तात् आत। अवोत्तरात्ता आत् अवदक्षिणात्ता आत् अवचोर्ध्वात्ता आत् अवादरात्ता आत् सर्वतो मां पाहि पाहि समन्तात् त्वं चिन्मयः त्वमानन्दमयस्त्वम् ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि त्वं प्रत्यक्षं ब्रह्मासि त्वं ज्ञानमयो विज्ञानमयोसि सर्वं जगदिदं तत्तो जायते सर्वं जगदिदं तत्तस्तिष्ठति सर्वम् जगदिदन्त्वयि लयमेष्यति सर्वम् जगदिदन्त्वयि प्रत्येति त्वम् भूमिरापो नलो निलो नभः त्वम् चत्वारि वा आक्पदानि त्वम् गुणत्रयातीतः त्वमवस्थात्रयातीतः त्वम् देहत्रयातीतः त्वम् कालत्रयातीतः मूलाधारस्थि नि शक्तियात्मकोगिनोध्याय नि ब्र् विष्णुस्व रुद्रस्मस्व अस्व वायुस्म सूर्यस्त चंद्रमा ब्रह्म भूर्भुवस्वरो गणातिं पूर्वमुच्चार्यवर्णातिं तदनन्तरम् अनुस्वारः परतरः अर्धेन्दुलसितम् तारेण रुद्धम् एतत्तवमनुस्वरूपं गकारः पूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारश्चान्त्यरूपम् बिन्दुरुत्तररूपम् नादः सन्धानम् सगुंहिता सन्धिः सैषा गणेशविद्या गणकऋषिः नितृद्गायत्रीच्छन्दः श्रीमहागणपतिर्देवता ओङ्गणपतये नमः एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्ती प्रचोदयात् एकदन्तं चतुर्हस्तं पाशमङ्कुशधारिणम् रदं च वरदं हस्तेर्बिभ्राणं मोषकध्वजं रक्तं लम्बोदरं शूर्पकर्णकं रक्तवाससं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सुपूजितम् भक्तानुकम्पिनं देवं जगत्कारणमच्युतम् आविर्भूतम् च सृष्ट्यादौ प्रकृते एः पुरुषात्परम् एवम् ध्यायति यो नित्यम् स योगी योगिनां वरः नमो रातपतये नमो गणपतये नमः प्रमथपतये नमस्तेस्तु लम्बोदरायैकदन्ताय विघ्ननाशिने शिवसुताय श्रीवरदमूर्तये नमः एतदथर्वशीर्षंयोधीते स ब्रह्मभूयाय कल्पते स सर्वविघ्नेर्न बाध्यते स सर्वतः सुखमेधते स पञ्चमहापापा आप्रमुच्यते सायमधीयानो दिवसकृतम् पापन्नाशयति प्रातरधीयानो पापन्नाशयति सायम् प्रातः प्रयुञ्जानो पापो पापो भवति सर्वत्राधीयानोपविघ्नो भवति धर्मार्थकाममोक्षम् च विन्दति इदमथर्वशीर्षमशिष्याय न देयम् यो यदि मोहा आद्दास्यति स पापेयान् भवति सहस्रावर्तनाद्यञ्काममधीते तन्तमनेन साधयेत् अनेन गणपतिमभिषिञ्चति स वा आग्मे भवति चतुर्थ्या मनश्चं जपति स विद्यावान्भवति इत्यथर्वणवाक्यम् ब्रह्माद्यावरणं विद्यात् न बिभेति कदाचनेति यो दूर्वाङ्कुरैर्यजति स श्रवणोपमो भवति यो लाजैर्यजति स भवति स भवति यो मोदकसहस्रेण यजति स वाञ्छितफलमवाप्नोति यः साध्यसमिद्भिर्यजति स सर्वम् लभते स सर्वम् लभते अष्टौ ब्राह्मणान् सम्यग्राहयित्वा सूर्यवर्चस्वी भवति सूर्यग्रहे महानद्यां प्रतिमा सन्निधौ वा जप्त्वा सिद्धमन्त्रो भवति महादोषात् प्रमुच्यते महापापात्रुच्य महाप्रत्यवाया प्रमुच्य सर्विदवती सर्विदवती एवं वेद इतुपनिषत ओम शांति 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 हरि ओम